एकादशोऽध्यायः। सूत उवाच गतप्राणं तु जाजानं बालं पुत्रं समीक्ष्य च चक्रुष मन्त्रिणः सर्वे परलोकस्य सत्क्रियाकां गङ्गातीरे दद्ददेहं भस्मप्रायं महीपतिम् अगुरुभिश्चाभियुक्तायां चिदायामध्यरोपयन् दुर्मरणे मृत्युशास्य चक्रुश्चैवर्द्वदैहिकं क्रियां पुरोहितस्तस्य वेदमन्त्रैर्विधानदः ददुर्दानानि विप्रेभ्यो गागर् सुवर्णं यदोचितम् अन्यं बहुविधं तत्र वस्त्राणि विविधानि च सुमूर्तत्ते सुदं बालं प्राजानां प्रीतिवर्धनं सिंहासने शुभे तत्र मन्त्रिणः सन्न्यवेशयन् पौराजानपदालोका चक्रुस्तुं निर्वदिंसितुं जनमेयज्जया नामा जाजलक्षणसंयुधं दात्रेदि शिक्षयामास राजचिह्नानि सर्ववशः दिने दिने वर्धमानः स बभूव महामतिः प्राप्ते चैकादशे वर्षे तस्मै कुलपुरोहितः यदोचितं ददौ विद्यां जग्राहः स यदोचितां धनुर्वेदं कृपपूर्णं ददावस्मै सुसंस्कृतम् अर्जुनाय यदा द्रोणः कर्णाय भार्गवो यदा सम्प्राप्तविद्यो बलवान् बभूव दुरतिक्रमः धनुर्वेदे तदा वेदे पारगः परमार्थविद् धर्मशास्त्रार्थकुशलः सत्यवादी जितेन्द्रियः चकार राज्यं धर्मात्मा पुरा धर्मसुदो यथा ततः सुवर्णवर्माख्यो राजा काशीपति किल वपुष्टमां शुभां कन्यां ददौ पारीक्षिताय च सदां प्राप्यासिदापाङ्गीं मुमुदे जनमे जयः काशीराजसुधां कान्तां प्राप्य राजा यदा पुरा विचित्रवीर्यो मुमुदे सुभद्रां च यदार्जुनः विजरारमहीपालो वनेषु उपवनेषु च तया कमलप्रत्याक्ष्य शक्त्या शतक्रदुर्जदा प्रजास्तस्य सुसन्तुष्टा बभूवो सुकलालिदाः मन्त्रिणः कर्मकुशला चक्रुकर्याणि सर्वशः एतस्मिन्नेव काले तु मुनिरुत्तङ्गमामकः तक्षकेण परिक्लिष्टो हस्तिनापुरमध्यगात् वैरस्यापक्षितं कोऽस्य प्रकुराद्यति चिन्तयन् परीक्षितः सुतं मत्वा तं नृपं समुपागतः कार्याकार्यं न जानासि समये नृपसत्तमाम् अकर्तव्यं करोष्यद्य कर्तव्यं न करोषि वै किं त्वां सम्भ्रातयाम्यद्य गदामर्शं निरुद्यमम् अभिरज्ञं मतन्त्रज्ञं बालचेष्टासमन्वितं जनमेजय उवाच किं वैरं न मया ज्ञातं न क्रीं प्रीति प्रतिकृतं मया तद्वदत्वं महाभाग करोमि यदनन्तरम् उत्तङ्ग उवाच पिता ते निहतो भूप तक्षकेण दुरात्मना मन्त्रिणस्त्वं समाहूय पृप्पच्छत्पृतनाशनं सूत उवाच तच्छ्रुत्वा वचनं राजा पप्रच्छ मन्त्रिसत्तमान् ऊजुस्ते द्विजशापेन दष्टसर्पेण वै मृतः जनमेजय उवाच शापोऽत्र कारणं राक्षः सप्तस्य मुनिना किल तक्षकस्य तु सुको दोषो ब्रूहि मे मुनिसत्तमा उत्तङ्ग उवाच तक्षकेण धनं दत्त्वा कश्यपः सन्निवारितः न सख्यं तक्षको वैरी पितृका तव भूपदे भार्यारुरो पुरा भूप दष्टा सर्पेण सामृता अभिवाहिता तु मुनिना जीविता च पुनः प्रिया रुरुणाभिकृता तत्र प्रतिज्ञा चादिदारुणा यं यं सर्पं प्रपश्यामि तं तं हन्यायुधेन वै एवं कृत्वा प्रतिज्ञां शस्त्रपाणिरुरुत्सदा व्यचरत् पृथिवीं राजन् निघ्नन् सर्पान्नितस्ततः एकदा सवने घोरं दुडुम्बं जरसान्विदम् अपश्यदण्डमुद्यम्य हन्तुं तं समुपाययौ अभ्यहन् ऋषितो विप्र तमुवाचाददुण्डुबः नापारात्मेनोमि ते विप्रकस्मान् मामभिहंसि वै रुरुवाच प्राणप्रिया मेदयिदा दष्टा सर्पेण सामृदा प्रतिज्ञेयं तदा सर्प दुःखितेन मया कृता डुण्डुब उवाच नाहं दशामि तेऽन्यवै ये दशन्ति भुजङ्गमाकां शरीरसमयोगेन न मां हिंसितुमर्हसि उत्तङ्ग उवाच श्रुत्वा तां मानुषीमाणिं सर्पोणोक्तां मनोहरां रुरुपप्रच्चकोऽसि त्वं कस्मात् डुडुम्बदां गतः सर्प उवाच ब्राह्मणोऽहं पुरा विप्र सकामे खगमाभिदाः विप्राधर्मभृतां श्रेष्ठः सत्यवादी जितेन्द्रियः समया वञ्चितो मर्ह्यात् सर्पकृत्वा च तार्णकं भयं च प्रापितोत्यर्थम् अग्निहोत्रगृहे स्थितः तेन भीतेन शप्तोऽहं विह्वलेनादिवेपिना भवत्सर्पो मन्दबुद्धे येनाहं दर्शितस्त्वया मया प्रसादितोत्यर्थं सर्पेणासौ द्विजोत्तमः
मामुवाजत्ततक्रोधात् किञ्चिदादिमवाप्य च रुरुत्से मोजिदाशाप स्यास्य सर्प भविष्यति प्रमदेस्तु सुदो नूनम् इति मां सोऽब्रवीद्वच सह सोऽहं सर्पोरुरुत्स्वं च शृणु मे परमं वचः अहिंसा परमो धर्मो विप्राणां नात्र संशयः दया सर्वत्र कर्तव्या ब्राह्मणेन विजानदा यज्ञादन्यत्र विप्रेन्द्र न हिंसा याज्ञी किमता उत्तङ्ग उवाच सर्पयेनोर्विनिर्मुक्तो ब्राह्मणोऽसौ रुरुत्सदः कृत्वा तस्य च शाम्बातं परित्यक्तं च हिंसनं विवाहिता तेन बाला मृदा सञ्जीविता पुनः कथनं सर्वसर्पाणां कृतं वैरमनुस्मरन् क्वं तु वैरं समुज्यस्य वर्तते पन्नकेश्वदा विमन्युर्भरतश्रेष्ठ पितृकादकरेषु वै अन्तरीक्षे मृतस्ताद स्नानदानविवर्जितः तस्योदारं च राजेन्द्र कुरु हत्वादपन्नकान् पितुर्वैरं न जानाति जीवन्नेवं मृदो हि सः दुर्गतिस्ते पितुस्तावत् आवतान हनिष्यसि अम्मामखं निशं कृत्वा कुरु यज्ञं नृपोत्तमां सर्पसत्रं महाराज पितुर्वैरमनुस्मरन् सूत उवाच इति तस्य वचः श्रुत्वा राजा जनमेजयस्तदा नेत्राभ्यामश्रुपादं च चकारादीव दुःखितः दिङ्मामस्तु सुन्दुर्भयदो वृदामानकरस्य वै पिता यस्य गतिं घोरां प्राप्तपन्नकपीडितः अद्यकं मगमारभ्य करोम्यप्यच्छिदं पितुः हत्वा सर्पान् सन्दिग्धो दीप्यमाने विभावसौ आहूय मन्त्रिणः सर्वान् राजा वचनमब्रवीत् कुर्वन्तः यज्ञसंरम्भं सम्भारं यथार्थं महिषमन्त्रिसत्तमाकां गङ्गातीरे शुभां भूमिं मापयित्वा द्विजोतमैः कुर्वन्तु मण्डपं स्वस्थाः शतस्तम्भं मनोहरं वेदियज्ञस्य कर्तव्या ममाद्यत् सचिवा खलु तदङ्गत्वे विधेयो वै सर्पतत्र संवित्सरः तक्षकस्तु पशुस्तत्र होदाङ्गो महामुनिः शीघ्रमाहूयदां विप्राः सर्वज्ञो वेदपारगाः सूत उवाच मन्त्रिणस्तु तदा चक्रुन् भूपवाक्यैर्विचक्षणाः यज्ञस्य सर्वसम्भारं वेदीं यज्ञस्य विस्तृतां हवने वर्तमानदु सर्पाणां तक्षको गतः इन्द्रं प्रति भयातोऽहं त्राहि मामिति चाब्रवीत् भयभीतं समाश्वास्य श्वासने सन्निवेश च ददाव भयमत्यर्थं निर्भयो भव पन्नग तमिन्द्रशरणं ज्ञात्वा मुनिर्दत्ता भयं तदा उत्तङ्गो ह्वयदुग्द्विन्यः सेन्द्रं कृत्वा नियन्त्रणं स्मृतस्तदा तक्षकेण यायावरकुलोद्भवः आस्तिको नाम नर्मात्मा जरत्कारुत्सुदो मुनिः तत्रागत्यं मुनिर्बाल तुष्टावज्जनमेजयं राजा तमर्चयामास दृष्ट्वा बालं सुपण्डितम् अर्चयित्वा निरुपस्थं चु चन्दयामास वाङ्निदैः सदुवद्व्रेवहाभाग यज्ञोऽयं विरमत्विधि सत्यबन्धो नृपुत्सेन पार्थितश्च पुनस्तदा होमं निर्वर्तयामास सर्पाणां मुनिव्याकृतः भारतं श्रावयामास वैशम्पायन विस्तरात् श्रुत्वा नृपतिः कामं न शान्तिम् अभिजग्निवान् व्यासं पप्रच्छ भूपालो मम शान्तिः कथं भवेत् मनोदि दह्यते कामं किं करोमि वदस्व मे पिता मे दुर्भगस्यैव मृतः पार्थः सुधात्मजः क्षत्रियाणां महाभाग सङ्ग्रामे मरणं वरं रमे वा मरणं व्यास गुरुहे वा विधिपूर्वकं मरणं च पितुर्मे दुन्दन्तरीक्षं मृदो वशः शान्त्युपायं वदस्वात्र तं च सत्यवती सुधा यदा स्वर्गं वजे व्रजादाशु पिता मे दुर्गतिं गतः इति श्रीदेवी भागवते द्वितीयस्कन्धे एकादशोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।